ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 19 श्लोका 8। अवाप्य कान्तां तनयां महीरुहां अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं तया रमध्वं दशलक्षवत्सरीं अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं। सुतः अस्तु दक्षः सुतोऽस्तु दक्षः ननु तत्क्षणात् च मां ननु तत्क्षणाच्च मां सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथ इति न्यगदः मुदा एव तान् न्यगदो मुदैव तान् प्रयास्यथेति न्यगदो मुदैव तान् सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैव तान् सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैव तान् अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैव तान् अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैव तान् अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैव तान् अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैव तान्।